सर्वेभ्यो नमो नमः। मित्राणि, वयं जानीमः अस्माकं जीवने धनस्य बहु महत्त्वं विद्यते, किन्तु तेषु प्रधानं धनं किम् इति विचारयामः चेत् सुभाषितकाराः विद्याधनम् एव बोधयन्ति। तस्य कारणं किम्? आगच्छन्तु पश्यामः। न चौरहार्यं न च राजहार्यं न भ्रातृभाज्यं न च भारकारी व्यये कृते वर्धत एव नित्यं विद्याधनं सर्वधन प्रधानम्। अर्थात चौराः विद्याधनस्य अपहरणं कर्तुं न शक्नुवन्ति, राजा अपि कररूपेण न नयति। मनुष्य सहोदराः विद्याधनस्य विभागं कर्तुं न प्रभवन्ति। मनुष्यस्य शिरसि विद्यायाः भारः न भवति। यदि मनुष्यः विद्यायाः व्ययं करोति तर्हि सा न्यूना न भवति, अपितु वर्धते एव। अतः विद्याधनं सर्वेषु धनेषु प्रधानं विद्यते। अस्तु, नमो नमः।